हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमो भगवते वासुदेवाय। श्रीमद्भागवते द्वितीयस्कन्धः। अथ प्रथमोऽध्यायः। श्रीशुक उवाच वरीयानेशते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः। वरीयानेशते प्रश्नः कृतो लोकहितो नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः। श्रोतव्यादीनि राजेन्द्रनृणां सन्ति सहस्रशः। अपश्यतामात्मतत्त्वं गृहेषु गृहमेधिनां। निद्रया ह्रियते नक्तं व्यवायेन च वा वयः। दिवाचार्थे हया राजन् कुटुम्बभरणेन वा। देहापत्यकलत्रादिष्वात्मसैन्येष्वसत्स्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति। तस्मात् भारत सर्वात्मा भगवानीश्वरो हरिः। श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम्। एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः। प्रायेण मुनयो राजन्निवृत्ता विधिषेधतः नैर्गुण्यस्थारमन्ते स्म गुणानुकथने हरेः। इदं भागवतं नाम पुराणं ब्रह्मसंहितम्। अधीतवान् द्वापरादौ पितुर्द्वैपायनादहं। परिनिष्ठितोऽपि नैर्गुण्ये उत्तमश्लोकलीलया। गृहीतचेता राजर्षे आख्यानं यदधीतवान् तदहं तेऽभिधास्यामि महापौरुषिको भवान्। यस्य श्रद्धधतामाशु स्यान्मुकुन्दे मतिः सति। एतन्निर्विद्यमानानाम् इच्छताम् अकुतो भयं। योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम्। किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह वरं मुहूर्तं विदितं घटेत श्रेयसे यतः। खट्वाङ्गो नाम राजर्षिर्ज्ञात्वे यत्तामिहायुषः। मुहूर्तात् सर्वमुत्सृज्य गतवान् अभयं हरिं। तवाप्येतर्हि कौरव्य सप्ताहं जीवितावधि। उपकल्पय तत्सर्वं तावद्यत्साम्परायिकम्। अन्तकाले तु पुरुष आगते गतसाध्वसः। छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेऽनुये च तं। गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः। शुचौ विविक्त आसीनो विधिवत्कल्पितासने। अभ्यसेन्मनसा शुद्धं त्रिवृद्ब्रह्माक्षरं परं। मनो यच्छेज्जितश्वासो ब्रह्मबीजम् अविस्मरन्। नियच्छेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः। मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद्धिया। तत्रैकावयवं ध्यायेदप्युच्छिन्नेन चेतसा। मनो निर्विषयं युक्त्वा ततः किञ्चन न स्मरेत्। पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति। रजस्तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः। यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलं। यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः। आशु सम्पद्यते योगो आश्रयं भद्रमीक्षतः। राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता। यादृशी वा हरेदाशु पुरुषस्य मनोमलं। श्रीशुक उवाच
जितासनो जितश्वासो जितसंगो जितेन्द्रियः स्थूले भगवतो रूपे मनस्सन्धारयेद्धिया विशेषस्तस्य देहोऽयं स्थविष्ठश्च स्थवीयसां यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलं पठन्ति पार्ष्णिप्रपदे रसातलं महातलं विश्वसृजोऽथ गुल्फौ तलातलं वै पुरुषस्य जङ्घे द्वे जानुनी सुतलं विश्वमूर्तेरुरुध्वजं वितलं चातलं च महीतलं तज्जघनं महीपते नभस्थलं नाभिसरो गृह्णन्ति उरस्थलं ज्योतिरनीकमस्य ग्रीवामहरवदनं वै जनोऽस्य तपोरराटीं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्राः कर्णौ दिशः श्रोत्रममुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणोऽस्य गन्धो मुखमग्निरुद्धः द्यौरक्षिणी चक्षुरभूत्पतङ्गः पक्ष्माण विश्लोरहनीयुभे च तद्भ्रूविजृम्भः परमेष्ठिधिष्ण्यम् आपोऽस्य तालूरस एव जिह्वा छन्दांस्यनन्तस्य शिरो गृह्णन्ति दंष्ट्रायमः स्नेहकलाद्विजानि हासो जलोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोधर एव लोभो धर्मस्तनो धर्मपथोऽस्य पृष्ठं कस्तस्य मेढ्रं वृषणौ च मित्रौ कुक्षः समुद्रागिरयोऽस्ति सङ्घाः नद्योऽस्य नाड्योततनोरुहाणि महीरुहा विश्वतनोर्नृपेन्द्र अनन्तवीर्यश्वसितं मातरिश्वागतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्यां कुरुवर्यभूम्नः अव्यक्तमाहुर्हृदयं मनश्च सचन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वाश्वतर्युष्ट्रगजानखानि सर्वे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिरसुरानीकवीर्यः ब्रह्माननं क्षत्रभुजो महात्मा विडूरुरङ्घ्रिश्रितकृष्णवर्णः नानाभिधाभिज्यगणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः इयानसावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्थविष्ठे मनस्वबुद्ध्या नयतोऽस्ति किञ्चित् स सर्वधीवृत्यनुभूत सर्वो आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेद्यत आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानवर्णने प्रथमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नंदनाय च नंदगोपकुमाराय गोविन्दाय नमो नमः। अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पुरा धारणयात्मयोनिर्नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्जेदममोघदृष्टिर्यथाप्ययात् प्राग्व्यवसायबुद्धिः शाब्दस्य हि ब्रह्मण एष पन्थाः यन्नामभिर्ध्यायति धीरपारथैः परिभ्रमंस्तत्र न विन्दतेऽर्थान् मायामये वासनयाशयानः अतः कविर्नामसु यावदर्थः स्यादप्रमत्तो व्यवसायबुद्धिः सिद्धेन्यथारथेन यतेत तत्र परिश्रमं तत्र समीक्षमाणः सत्यां क्षितौ किं कशिपोः प्रयासैर्बाहौ स्वसिद्धेयुपबर्हणैः किं सत्यञ्जलौ किं पुरुधान्नपात्र्या दिग्वल्कलादौ सति किं दुकूलैः चीराणि किं पथि न सन्ति दिशन्ति भिक्षां नैवाङ्घ्रिपाः परभृतः सरितोऽप्यशुष्यन् रुद्धा गुहाः किमजितोऽवतिनोपसन्नान् कस्माद्भजन्ति कवयो धनदुर्मदान्धान् एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवानन्तः तं निर्वृतो नियतार्थो भजेत संसारहेतु परमश्च यत्र
कस्तां त्वनादृत्य परानुचिन्तां ऋते पशून् असतीं नाम युञ्ज्यात् पश्यञ्जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाणं केचित् स्वदेहान्तर्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्जरथाङ्गशङ्खगदाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायते क्षणं कदम्बकिञ्जल्कपिशङ्गवाससं लसन्महारत्नहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम् उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्नकन्धरम् अम्लानलक्ष्म्यावनमालयाचितं विभूषितं मेखलयाङ्गुलीयकैर्महाधनैर्नूपुरकङ्कणादिभिः स्निग्धामलाकुञ्चितनीलकुन्तलैर्विरोचमानाननहासपेशलम् अदीनलीलाहसिते क्षणोल्लसद्भ्रूभङ्गसंसूचितभूर्यनुग्रहम् ईक्षेत चिन्तामजमेनमीश्वरं यावन्मनोधारणयावतिष्ठते एकैकशोङ्गानि धियानुभावयेत् पादादियावद्धसितं कदाभृतः जितं जितं स्थानमपोहि यधारयेत् परं परं शुध्यति धीर्यथा यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावत् स्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयतः स्मरेत स्थिरं सुखं चासनमाश्रितो यतिर्यदा जिहासूरिममङ्गलोकं काले च देशे च मनो न सज्जयेत् प्राणान् यच्छेन्मनसा जितासु मनस्पबुद्ध्यामलया नियम्यो क्षेत्रज्ञ एतां निनयेत्तमात्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् न यत्र कालो निमिषां परः प्रभुः कुतो नु देवा जगतां य ईशरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानम् परं पदं वैष्णवमामनन्ति तद्यन्नेति नेतीत्यतदुत्स्यसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्यार्हपदं पदे पदे इत्थं मुनिस्तु परमेद्यवस्थितो विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिना पीड्यगुदं ततो निलं स्थानेषु षट्सून्नमयेज्यतक्लमः नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् उदानगत्योरसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत तस्माद्भ्रवोरन्तरमुन्नयेत निरुद्धसप्तायतनोऽनपेक्षः स्थित्वा मुहूर्तार्धमकुण्ठदृष्टिर्निर्भिद्यमूर्धन् विसृजेत्परं गतः यदि प्रयास्यन्नृपपारमेष्ठ्यं वैहायसानामुत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्तर्बहिस्त्रिलोक्याः पवनान्तरात्मनां न कर्मभिस्तां गतिमाप्नुवन्ति विद्यातपो योगसमाधिभाजां वैश्वानरं याति विहाय सा गतः सुषुम्णया ब्रह्मपथेन शोचिषा विधूतकल्कोऽथ हरेरुदस्तात् प्रयाति चक्रं नृपशैषुमारं तद्विश्वनाभिं प्रतिवर्त्य विष्णोरडीयसा विरजेनात्मनैकः नमस्कृतं ब्रह्मविदामुपैति कल्पायुषो यद्विबुधारमन्ते अथो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्याति सिद्धेश्वरजुष्टधिशल्यं यद्वैपरारध्यं तदुपारमेष्ठ्यं न यत्र शोको न जरा न मृत्युर्नार्तिर्न चोद्वेगरिते कुतश्चित् यच्चित्ततो दह कृपया निदं विदां दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयस्तेनात्मना पूर्णलमूर्तिरत्वरन् ज्योतिर्मयो वायुमपेत्यकाले वायवात्मनाखं बृहदात्मलिङ्गं घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी स भूतसूक्ष्मेन्द्रियसन्निकर्षम् मनोमयं देवमयं विकार्यं संसाद्यगत्या सह तेन याति विज्ञानतत्त्वं गुणसन्निरोधं तेनात्मनात्मानमुपैति शान्तम् आनन्दमानन्दमयोऽवसाने तां गतिं भागवतीं गतो यः स वै पुनर्नेह विषज्यतेऽङ्ग एते श्रुतीते नृपवेदगीते त्वयाभिपृष्टे सनातने च ये वै पुरा ब्रह्मण आह पृष्टे आराधितो भगवान् वासुदेवः न हि यतोऽन्यः शिवः पन्था विशतः संसृताविह वासुदेवे भगवती भक्तियोगो यतो भवेत् भगवान् ब्रह्मकार्ष्ण्येन त्रिरन्वीक्ष्य मनीषया तदध्यवस्यत्कूटस्थो रतिरात्मन्यतो भवेत् भगवान् सर्वभूतेषु लक्षितस्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्द्रष्टा लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम्
पिबन्ति ये भगवत आत्मनः सतां कथामृतं श्रवणपुटेषु संभृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थावर्णनं नाम द्वितीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच एवमेतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम् इन्द्रमिन्द्रियकामस्तु प्रजाकामः प्रजापतीं देवीं मायां तु श्रीकामस्तेजस्कामो विभावसुं वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् अन्नाद्यकामस्त्वदितिं स्वर्गकामोदितेः सुतान् विश्वान् देवान् राज्यकामः साध्यान् संसाधको विषामायुष्कामोऽश्विनौ देवौ पुष्टिकामो इलां यजेत् प्रतिष्ठा कामः पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकामः सर्वेषां यजेत परमेष्ठिनं यज्ञं यजेत् यशस्कामः कोशकामः प्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतीं धर्मार्थ उत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनानोजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निर्वृतिं त्वभिचरन् यजेत् कामकामो यजेत् सोमम् अकामः पुरुषं परम् अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावानेव यजताम् इह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवतसङ्गतः ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रम् आत्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्यसम्मतपथस्त्वथ भक्तियोगः को निर्वृतो हरिकथासुरतिन्न कुर्यात्। शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयास किं ऋषिं कविम् एतच्छ्रूषतां विद्वन्सूतनोर्हसि भाषितुं कथा हरिकथोदर्काः सतां स्युः सदसि ध्रुवम् स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकैः क्रीडन् कृष्णक्रीडां य आददे वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय कुलोदाराः सतां स्युर्हि समागमे आयुर्हरति वै पुंसाम् उद्यन्नस्तं च यन्नसौ तस्यर्थे यत्क्षणो नीत उत्तमश्लोकवार्तया तरवः किन्न जीवन्ति भस्त्राः किन्न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्रामपशवो परे श्वविड्वराहोष्ट्रखरैः संस्तुतः पुरुषः पशुः न यत्कर्णपथोपेतो जातु नाम कदाग्रजः बिलेबतोरुक्रमविक्रमान् येन शृण्वतः कर्णपुटे नरस्य जिह्वा सती दार्दुरिके वसूत न चोपगायत्युरुगाय गाथाः भारः परं पट्टकिरीटजुष्टम् अप्युत्तमाङ्गं ननमेन्मुकुन्दं शावौ करौ नो कुरुतः सपर्यां हरेर्लसत्काञ्चनकङ्कणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणां तौ द्रुमजन्मभाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ जीवञ्छवो भागवताङ्घ्रिरेणुं न जातुमर्त्योऽभिलभेत यस्तु श्रीविष्णुपद्यामनुजस्तुलस्याः श्वसञ्छवो यस्तु न वेदगन्धं तदश्मसारं हृदयं बतेदं यद्गृह्यमाणैर्हरिनामधेयैः न विक्रियेताथ यदा विकारो नेत्रे जलं गात्ररुहेषु हर्षः अथाभिधेहि यङ्गमनोनुकूलं प्रभाषसे भागवतप्रधानः यदा वैयासकिरात्मविद्या विशारदो नृपतिं साधु पृष्टः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे तृतीयोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने
प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ चतुर्थोऽध्यायः। सूत उवाच वैयासकेरिति वचस्तत्त्वनिश्चयमात्मनः उपधार्य मतिं कृष्णे औत्तरेयः सतीं व्यधात्। आत्मजाया सुताकार पशुद्रविडबन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां जहौ। पपृच्छ चेममेवार्थं यन्मां पृच्छथ सत्तमाः। कृष्णानुभावश्रवणे श्रद्दधानो महामनाः। संस्थां विज्ञाय सन्न्यस्य कर्मत्रैवर्गिकञ्चयत्। वासुदेवे भगवति आत्मभावं दृढं गतः राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानघो। तमो विशीर्यते मह्यं हरेः कथयतः कथाम्। भूय एव विवित्सामि भगवानात्ममायया यथेदं सृजते विश्वं दुर्विभाव्यमधीश्वरैः। यथा गोपायते विभुर्यथा संयच्छते पुनः यां यां शक्तिमपाश्रित्य पुरुशक्तिः परः पुमान्। आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः। दुर्विभाव्यमिवाभाति कविभिश्चापि चेष्टितं यथा गुणांस्तु प्रकृतेर्युगपत्क्रमशोऽपि वा बिभर्ति भूरिशस्त्वेकः कुर्वन् कर्माणि जन्मभिः। विचिकित्सितमेतन्मे ब्रवीतु भगवान् यथा शाब्दे ब्रह्मणि निष्णातः परस्मैश्च भवान् खलु। सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः ऋषिकेशमनुस्मृत्य प्रतिवक्तुं प्रचक्रमे। श्रीशुक उवाच नमः परस्मै पुरुषाय भूयसे सदुद्भवस्थाननिरोधलीलया गृहीतशक्तित्रितया यदेहिनाम् अन्तर्भवायानुपलक्ष्य वर्त्मने। भूयो नमः सद्वृजिनच्छिदे सताम् असम्भवाय किल सत्त्वमूर्तये। पुंसां पुनः पारमहंस्य आश्रमे व्यवस्थितानामनुवृग्यदाशुषे। नमो नमस्तेऽस्तु वृषभाय सात्वतां विदूरकाष्ठाय मुहुर्कुयोगिनां। निरस्तसाम्यातिशयेन राधसा स्वधामनि ब्रह्मणिरञ्जते नमः। यत्कीर्तनं यत्स्मरणं यदीक्षणं यद्वन्दनं यच्छ्रवणं यदर्हणं लोकस्य सद्यो विधुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः। विचक्षणायच्चरणोपसादनात् सङ्गम्प्युतस्योभयतोऽन्तरात्मनः विन्दन्ति हि ब्रह्मगतिं गतक्लमास्तस्मै सुभद्रश्रवसे नमो नमः। तपस्विनो दानपरा यशस्विनो मनस्विनो मन्त्रविदः सुमङ्गलाः क्षेमं न विन्दन्ति विना यदर्पणं तस्मै सुभद्रश्रवसे नमो नमः। किरातहूडान्ध्रपुलिन्दपुल्कसा आभीरकङ्कायवनः खसादयः येन्ये च पापा यदुपाश्रयाश्रयाः शुध्यन्ति तस्मै प्रभविष्णवे नमः। स एष आत्मात्मवताम् अधीश्वरस्त्रयीमयो धर्ममयस्तपोमयः गतव्यलीकैरजिशङ्करादिभिर्वितर्क्यलिङ्गो भगवान् प्रसीदताम्। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकवृष्णिसात्वतां प्रसीदतां मे भगवान् सतां पतिः। यदङ्घ्रियभिध्यानसमाधिधौतया धियानुपश्यन्ति हि तत्त्वमात्मनः वदन्ति चैतत्कवयो यथा रुचं समे मुकुन्दो भगवान् प्रसीदतां। प्रचोदिता येन पुरा सरस्वती वितन्वताजश्च सतीं स्मृतिं हृदि स्वलक्षणा प्रादुरभूत् किलास्यतः समे ऋषीणां ऋषभः प्रसीदतां। भूतैर्महद्भिर्य इमाः पुरो विभुर्निर्मायशेते यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृषीष्ट भगवान् वचांसि मे। नमस्तस्मै भगवते वासुदेवाय वेधसे पपुर्ज्ञानमयं सौम्यायन्मुखाम्बुरुहासवम्। एतदेवात्मभूराजन्नारदाय पिपृच्छते वेदगर्भोऽभ्यदात् साक्षात् यदाह हरिरात्मनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे चतुर्थोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय
देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ पञ्चमोऽध्यायः। नारद उवाच देवदेव नमस्तेऽस्तु भूतभावनपूर्वज तद्विजानीहि यज्ज्ञानमात्मतत्त्वनिदर्शनं यद्रूपं यदधिष्ठानं यतसृष्टमिदं प्रभो यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः सर्वं ह्येतद्भवान् वेद भूतभव्यभवत्प्रभुः करामलकवद्विश्वं विज्ञानावसितं तव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकश्रियसि भूतानि भूतैरेवात्ममायया आत्मन् भावयसेतानि न पराभावयन् स्वयम् आत्मशक्तिमवष्टभ्य ऊर्डनाभिरिवाक्लमः नाहं वेद परं ह्यस्मिन्नापरं न समं विभो नामरूपगुणैर्भाव्यं सतसत्किञ्चिदन्यतः स भवानचरद्घोरं यत्तपस्सु समाहितः तेन खेदयसे नस्त्वं पराशङ्कां प्रयच्छसि एतन्मे पृच्छतः सर्वं सर्वज्ञसकलेश्वर विजानीहि यथैवेदमहं बुद्ध्येनुशासितः ब्रह्मोवाच सम्यक् कारुणिकश्चेदं वत्सते विचिकित्सितं यदहं चोदितः सौम्य भगवद्वीर्यदर्शने नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं यथार्कोऽग्निर्यथा सोमो यथर्क्षग्रहतारकाः तस्मै नमो भगवते वासुदेवाय धीमहि यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य स्थातुमीक्षापथे मुया विमोहिता विकथन्ते ममाहमिति दुर्धियः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन्न चान्योऽर्थोऽस्ति तत्त्वतः नारायणपरा वेदा देवा नारायणाङ्गजाः नारायणपरा लोका नारायणपरा मखाः नारायणपरो योगो नारायणपरं तपः नारायणपरं ज्ञानं नारायणपरा गतिः तस्यापि दृष्टुरीशस्य कूटस्थस्याखिलात्मनः सृज्यं सृजामि सृष्टोऽहम् ईक्षयैवाभिचोदितः सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु गृहीता मायया विभुः कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः स एष भगवान् लिङ्गैस्त्रिभिरेभिरधोक्षजः स्वलक्ष्यतगतिर्ब्रह्मन् सर्वेषां मम चेश्वरः कालं कर्मस्वभावञ्च मायेषु मायया स्वया आत्मनि यदृच्छया प्राप्तं विबुभूषुरुपाददे कालाद्गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत् महतस्तु विकुर्वाणाद्रजसत्त्वोप बृंहितात् तमः प्रधानस्त्वभवद्द्रव्यज्ञानक्रियात्मकः सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा वैकारिकस्तेजसश्च तामसश्चेति यद्भिदा द्रव्यशक्तिः क्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो तामसादपि भूतादेर्विकुर्वाणादभून्नभः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टृदृश्ययोः नभसोऽथ विकुर्वाणादभूत् स्पर्शगुणोऽनिलः परान्वयाच्छब्दवांश्च प्राण ओजस्सहो बलं वायोरपि विकुर्वाणात् कालकरवस्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणादासीदम्भोरसात्मकं रूपवत् स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणादम्भसो गन्धवानभूत् परान्वयात् रसस्पर्शशब्दरूपगुणान्वितः वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वातारकप्रचेतोष्विवह्नीन्द्रोपेन्द्रमित्रकाः तैजसात्तु विकुर्वाणादिन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिर्बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वग्घ्राणदृग्जिह्वा वाग्दोरमेढ्राङ्घ्रिपायवः यदैते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदा यतननिर्माणेन शेकुर्ब्रह्मवित्तमम्
तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयं ससृजुर्ह्यदः वर्षपूगसहस्रान्ते तदण्डमुदकेशयं कालकर्मस्वभावस्थो जीवो जीवमजीवयत् स एव पुरुषस्तस्मादण्डं निर्भिद्य निर्गतः सहस्रोरवङ्घ्रिबाहुवक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः पुरुषस्य मुखं ब्रह्मक्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्यां भवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकः स्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लिप्तं ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तुतलातलं महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पंचमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नंदनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ षष्ठोऽध्यायः। ब्रह्मोवाच वाचां भन्नेर्मुखं क्षेत्रं छन्दसां सप्तधातवः हव्यकव्यामृतान्नानां जिह्वा सर्वरसस्य च सर्वासूनां च वायोश्च तन्नासे परमायने अश्विनोरोषधीनां च घ्राणो मोदप्रमोदयोः रूपाणां तेजसां चक्षुर्दिवः सूर्यस्य चाक्षिणी कर्णो दिशा च कर्णो दिशां च तीर्थानां श्रोत्रमाकाशशब्दयोः तद्गात्रं वस्तुसाराणां सौभगस्य च भाजनं त्वगस्य स्पर्शवायोश्च सर्वमेधस्य चैव हि रोमाण्युद्भिज्यजातीनां यैर्वायज्ञस्तु सम्भृतः केशश्मश्रुनखान्यस्य शिलालोहाभ्रविद्युतां बाहवो लोकपालानां प्रायशः क्षेमकर्मणां विक्रमो भूर्भुवस्वश्च क्षेमस्य शरणस्य च सर्वकामवरस्यापि हरेश्चरणास्पदम् अपां वीर्यस्य सर्गस्य पर्जन्यस्य प्रजापतेः पुंसश्चिष्ण उपस्थस्तु प्रजात्यानन्दनिर्वृतेः पायुर्यमस्य मित्रस्य परिमोक्षस्य नारद हिंसाया निर्ऋतेर्मृत्योर्निर्यस्य कुतः स्मृतः पराभूतेरधर्मस्य तमसश्चापि पश्चिम नाड्यो नदनदीनां तु गोत्राणामस्ति संहतिः अव्यक्तरससिन्धूनां भूतानां निधनस्य च उदरं विदितं पुंसो हृदयं मनसः पदं धर्मस्य ममतभ्यं च कुमाराणां भवस्य च विज्ञानस्य च सत्त्वस्य परस्यात्मा परायणम् अहं भवान् भवश्चैव त इमे मुनयोऽग्रजाः सुरासुरनरा नागाः खगां मृगसरीसृपाः गन्धर्वाप्सरसो यक्षा रक्षो भूतगणो रगाः पशवः पितरः सिद्धा विद्याध्राश्चारणाद्रुमाः अन्ये च विविधा जीवा जलस्थलनभौकसः ग्रहर्क्षकेतवस्तारास्तडितः स्तनयत्नवः सर्वं पुरुष एवेदं भूतं भव्यं भवच्च यत् तेनेदमावृतं विश्वं वितस्तिमधितिष्ठति स्वधिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपंस्तपत्यन्तर्बहि पुमान् सौमृतस्याभयस्येषो मर्त्यमन्नं यदत्यगात् महिमेषिततो ब्रह्मन् पुरुषस्य दुरत्यजः पादेषु सर्वभूतानि पुंसः स्थितिपदो विदुः अमृतं क्षेमम् भयं त्रिमूर्ध्नोधाय मूर्धसु पादास्त्रयो बहिश्चासन्न प्रजानां य आश्रमाः अन्तस्त्रलोक्यास्त्वपरो गृहमेधो बृहद्व्रतः श्रुति विचक्रमे विश्वंसासनानशने उभे यदविद्या च पुरुषस्तु भयाश्रयः यस्मादण्डं विराट् जज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यमत्यगाद् विश्वं गोभिः सूर्य इवातपन् यदास्य नाभ्यान्नलिनादहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवादृते तेषु यज्ञ
यज्ञस्य पशवः स वनस्पतयः कुशाः इदं च देवी अजनं कालश्चोरुगुणान्वितः वस्तून्योषधयः स्नेहा रसलोहं मृदो जलं ऋचोऽयुंषि सामानि चातुर्होत्रं च सत्तमो नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः सङ्कल्पस्तन्त्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणम् पुरुषावयवैरेते सम्भाराः सम्भृता मया इति सम्भृतसम्भारः पुरुषावयवैरहं तमेव पुरुषं यज्ञं तेनैव यजमीश्वरम् ततस्ते भ्रातर इमे प्रजानां पतयो नवो अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजरे ऋषयो परे पितरो विबुधा दैत्या मनुष्याः क्रतुभिर्विभुं नारायणे भगवती तदितं विश्वमाहितं गृहीतमायोरुगुणः सर्गादावगुणस्वतः सृजामि तन्नियुक्तोऽहं हरो हरति तद्वशः विश्वं पुरुषरूपेण परिपाति त्रिशक्तिधृक् इति ते विहितं तात यथेदमनुपृच्छसि नान्यद् भगवत किञ्चिद् भाव्यं सदसदात्मकं न भारती मेऽङ्गमृषोपलक्ष्यते न वै क्वचिन्मे मनसो मृषा गतिः न मे हृषीकाणि पतन्त्यसत्पथे यन्मे हृदौत्कण्ठ्यवताद्धृतो हरिः सोऽहं समाम्नायमयस्तपोमयः प्रजापतीनामभिवन्दितः पतिः आस्थाय योगं निपुणं समाहितः तं नाध्यगच्छं यत आत्मसम्भवः नतोऽस्म्यहं तच्चरणं समीयुषां भवच्छिदं स्वस्त्ययनं सुमङ्गलं यो हि आत्ममाया विभवं स्म पर्यगात् यथा नभः स्वान्तमथा परे कुतः नाहं न यूयं यदृतां गतिं विदुर्न वामदेवः किमुता परे सुराः तन्मायया मोहितबुद्धयस्त्विदम् विनिर्मितं चात्मसमं विचक्ष्महे यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विदन्ति तत्त्वेन तस्मै भगवते नमः स एष आद्यः पुरुषः कल्पे कल्पे सृजत्यजः आत्मात्मन्यात्मनात्मानं संयच्छति च पाति च विशुद्धं केवलं ज्ञानं प्रत्यक्सम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयं ऋषे विदन्ति मुनयः प्रशान्तात्मेन्द्रियाशयाः यदा तदेवासत्तर्कैस्तिरोधीयेत विप्लुतम् आद्योऽवतारः पुरुषः परस्य कालस्वभावः सदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट् स्वराट् स्थास्नुचरिष्णुभूम्नः अहं भवो यज्ञ इमे प्रजेशा दक्षादयो ये भवदादयश्च स्वरलोकपालाः खगलोकपालाः नृलोकपालास्तललोकपालाः गन्धर्वविद्याधरचारणेशा ये यक्षरक्षोरगनागनाथाः ये वा ऋषीणां ऋषभाः पितॄणां दैत्येन्द्रसिद्धेश्वरदानवेन्द्राः अन्ये च ये प्रेतपिशाचभूत कूष्माण्डयादो मृगपक्ष्यधीशाः यत्किञ्च लोके भगवन्महस्वत् ओजः सहस्वद्बलवत्क्षमावत् श्रीह्रीविभूत्यात्मवदद्भुतारणं तत्त्वं परं रूपवदस्वरूपं प्राधान्यतो यान् नृष आमनन्ति लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषाय शोषान् अनुक्रमिष्येत इमान् सुपेशान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे षष्ठोऽध्यायः।
कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। अथ सप्तमोऽध्यायः ब्रह्मोवाच यत्रोद्यतः क्षितितलोद्धरणाय बिभ्रत्क्रौडीं तनुं सकलयज्ञमयीमनन्तः अन्तर्महार्णव उपागतमादिदैत्यं तं दंष्ट्रयाद्रिमिव वज्रधरो ददार जातो रुचेरजनयत्सु यमान् सुयज्ञ आकूतिसूनुरमरानथ दक्षिणायां लोकत्रयस्य महतीमहरद्यदारतिं स्वायम्भवेन मनुना हरिरित्यनूक्तः यज्ञे च करदमगृहे द्विजदेवहूत्यां स्त्रीभिः समं नवभिरात्मगतिं स्वमात्रे ऊचे आत्मशमलं गुणसङ्गपङ्कम् अस्मिन् विधूय कपिलस्य गतिं प्रपेदे अत्रैरपत्यमभिकाङ्क्षत आहतुष्टो दत्तो मयाहमिति यद्भगवान् स दत्तः यत्पादपङ्कजपरागपवित्रदेहा योगर्धिमापुरुभयीं यदुहैहयाद्याः तप्तं तपो विविधलोकसृक्षयामे आदौ सनात् स्वतपसः स चतुस्सनोऽभूत् प्राक्कल्पसम्प्लवविनष्टमिहात्मतत्त्वम् सम्यक् जगादमुनयो यदचक्षतात्मन् धर्मस्य दक्षदुहितर्यजनिष्ठमूर्त्यां नारायणो नर इति स्वतपः प्रभावः दृष्ट्वा तमनो भगवतो नियमावलोपं देव्यस्त्वनङ्गप्रीतना घटितुं न शेकुः कामं दहन्ति कृतिनो ननु रोषदृष्ट्या रोषं दहन्तमुत तेन दहन्त्यसह्यं सोऽयं यदन्तर्मलं प्रविशन् बिभेति कामः कथन्नु पुनरस्य मनः शयेत विद्धः सपत्न्युदितपत्रिभिरन्तिराज्ञो बालोऽपि सन्नुपगतस्तपसे वनानि तस्मादाध्रुवगतिं गृणते प्रसन्नो दिव्याः स्तुवन्ति मुनयो यदुपर्यधस्तात् यद्वेनमुत्पथगतं द्विजवाक्यवज्रविपुलिष्टपौरुषभगं निरये पतन्तं त्रात्वार्थितो जगति पुत्रपदं च लेभे दुग्धा वसूनि वसुधा सकलानि येन नाभेरसा वृषभ आससुदेवि सूनुर्यो वै चचार समदृग्जडयोगचर्याम् यत्पारमहंस्यमृषयः पदमामनन्ति स्वस्थः प्रशान्तकर्णः परिमुक्तसङ्गः सत्रे ममास भगवान् हयशीरशाथो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्दोमयो मखमयो किल देवतात्मा वाचो बभूवुरुषतिः श्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुनोपलब्धः क्षोडीमयो निखिलजीवनिकायकेतः विस्रंसितानुरुभजे सलिले मुखान्मे आदाय तत्र विजहार हवेदमार्गान् क्षीरो दधावमरदानवयूथपानाम् उन्मथनताम् अमृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुरविदधार गोत्रं निद्राक्षणोद्रिपरिवर्तकषाळकण्डुः त्रैविष्टपोरुभयः सनृसिंहरूपं कृत्वा भ्रमद्भ्रुकुटिदंष्ट्रकरालवक्त्रं दैत्येन्द्रमाशु गदयाभिपतन्तमारात् ऊरौ निपात्य विददार नखैः स्फुरन्तम् अन्तःसरस्युरुबलेन पदे गृहीतो ग्राहेण यूथपतिरम्बुजहस्त आर्तः आहेदमादिपुरुषाखिललोकनाथ तीर्थश्रवश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थिनमप्रमेयश्चक्रायुधः पतगराजभुजाधिरूढः चक्रेण नक्रवदनं विनिपाट्य तस्माद्धस्ते प्रगृह्य भगवान् कृपयोज्जहार ज्यायान् गुणैरवरजोऽप्यदितिः सुतानां लोकान् विचक्रम एमान्यदथाधियज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन याच्यां ऋते पथि चरन् प्रभुभिर्न चाल्यः नारथो बलेरयमुरुक्रमपादशौचमापशिखाधृतवतो विबुधाधिपत्यं यो वै प्रतिश्रुतमृतेन चिकीर्षदन्यत् आत्मानमङ्गशिरसा हरयेऽभिमेने तुभ्यं च नारदभृशं भगवान् विवृद्धभावेन साधु परितुष्ट उवाच योगं
व्याख्यानञ्च भागवतमात्मसतत्त्वदीपं यद् वासुदेवशरणा विदुरञ्जसैव चक्रञ्च दिक्ष्वविहतं दशसुस्वतेजो मन्वन्तरेषु मनुवंशधरो बिभर्ति दुष्टेषु राजसुदमं व्यदधात् स्वकीर्तिं सत्ये त्रिपृष्ठ उशतीं प्रथयैश्चरित्रैः धन्वन्तरिश्च भगवान् स्वयमेव कीर्तिर्नाम्नां नृणां पुरुरुजां रुज आशुहन्ति यज्ञे च भागममृतायुरवावरुन्ध आयुश्च वेदमनुशास्त्यवतीर्य लोके क्षत्रं क्षयाय विधिनोपभृतं महात्मा ब्रह्मद्भृगुज्झितपथं नरकार्तिलिप्सु उद्यन्त्यसाववनिकण्टकमुग्रवीर्यस्त्रिःसप्तकृत्व उरुधारपरश्वधेन अस्मत्प्रसादसुमुखः कलया कलेश इक्ष्वाकुवंश अवतीर्य गुरुर्निदेशे तिष्ठन् वनं सदयितानुज आविवेश यस्मिन् विरुध्य दशकन्धर आरतिमार्चत् यस्मा अदादुदधिरूढभयाङ्गवेपो मार्गं सपद्यरिपुरं हरवद्दिधक्षोः दूरे सुहृन्मथितरोषसुषोडदृष्ट्या तातप्यमानमकरोरगनक्रचक्रः वक्षस्थलस्पर्शरुगडमहेन्द्रवाह दन्तैर्विडम्बितककुब्जुष ऊढहासं सद्यो स्वभिः सह विनिश्यति दारहर्तुर्विस्फुर्जितैर्धनुष उच्चरतोऽधिसैन्ये भूमेः सुरेतरवरूथ विमर्दितायाः क्लेशव्ययाय कलयासितकृष्णकेशः जातः करिष्यति जनानुपलक्ष्य मार्गः कर्माणि चात्ममहिमोपनिबन्धनानि तोकेन जीवहरणं यदुलौकिकायास्त्रैमासिकस्य च पदाशकटोपवृत्तः यद्रिङ्गतान्तर्गतेन दिविस्पृशोर्वा उन्मूलनं पितरथार्जुनयोर्न भाव्यम् यद्वै व्रजे व्रजपशून् विशतोऽयपीथान् पालांस्त्वजीवयदनुग्रहदृष्टिवृष्ट्या तच्छुद्धयेति विषवीर्यविलोलजिह्वमुच्चाटयष्य दुरगं विहरन् हृदिन्यां तत्कर्म दिव्यमिव यन्निशि निश्शयानं दावाग्निनाशुचिवने परिदह्यमाने उन्नेष्यति व्रजमतो वसितान्तकालं नेत्रे पिधाय्य सबलो नधिगम्य वीर्यः गृह्णीत यद्यदुपबन्धममुष्यमाता शुल्बं सुतस्य न तु तत्तदमुष्यमाति यज्जृम्भतोऽस्य वदने भुवनानि गोपी संवीक्ष्य शङ्कितमनाः प्रतिबोधितासीत् नन्दं च मोक्ष्यति भयाद् वरुणस्य पाशात् गोपान् विलेषु पिहितान् वयसूनुना च अह्न्यापृतं निशिशयानमतिश्रमेण लोकं विकुण्ठमुपनेष्यति गोकुलं स्म गोपैर्मखे प्रतिहते व्रजविप्लवाय देवेऽभिवर्षति पशून् कृपयारिरक्षुः धरतोच्छ्रीलीन्द्रमिव सप्तदिनानि सप्तवर्षो महिद्रमनघैककरे सलीलं क्रीडन् वने निशिनिशाकररश्मिगौर्यां रासोन्मुखः कल्पदायतमूर्छितेन उद्दीपितस्मररुजां व्रजभृद्वधूनां हर्तुर्हरिष्यति शिरोधनदानवस्य ये च प्रलम्बखरदरदुरकेश्यरिष्टमल्लेभकंसयवनाः कुजपौण्ड्रकाद्याः अन्ये च शाल्वकपिबल्वलदन्तवक्त्र सप्तोक्षशम्बरविदूरथरुक्मिमुख्याः ये वामृधे समितिशालिन आत्तचापाः काम्बोजमत्स्यकुरुकैकैसृञ्जयाद्याः यास्यन्त्यदर्शनमलं बलपार्थ भीमो व्याजाहुवजेन हरिणा निलयं तदीयं कालेन मीलितधियामुपमृश्य नृणां स्तोकायुषां स्वनिगमो बत दूरपारः आविर्हितस्त्वनुयुगं सहि सत्यवत्यां वेदद्रुमं विटपशो विभजिष्यति स्म देवद्विषां निगमवर्त्मनि निष्ठितानां पूर्भिर्मयेन विहिताभिरदृश्यतूर्भिः लोकान् घ्नतां मतिविमोहमतिप्रलोभम् वेषं विधाय बहुभाष्यत औपधर्म्यं यर्हि आलयेष्वपि सतां न हरिः कथाः स्युः पाखण्डिनो द्विजना वृषला नृदेवाः स्वाहा स्वधा वषडिति स्म गिरो न यत्र शास्ता भविष्यति कलेर्भगवान् युगान्ते सर्गे तपोहमृषयो नवये प्रजेशाः स्थाने च धर्ममखमन्वमरावनीशाः अन्ते तु धर्महरमन्युवशासुराद्या मायाविभूतय इमाः पुरुशक्तिभाजः विष्णोर्नवीर्यगणनां कतमोर्हतीह यः पार्थिवान्यपि कविर्विममेरजांसि च स्कम्भयः सरंहसा स्खलतात्रिपृष्ठं यस्मात्त्रिसाम्यसदनादुरुकम्पयानं नान्तं विनाम्यहममीमुनयोऽग्रजास्ते मायाबलस्य पुरुषस्य कुतोपरेये गायन् गुणान् दशशताननादिदेवः शेषोऽधुनापि समवस्यति नास्य पारं येषां स एव भगवान् दययेदनन्तः सर्वात्मनाश्रितपदो यदि व्यलीकं ते दुस्तरामतितरन्ति च देवमायां नैषां ममाहमिति धीः श्वश्रिगालभक्ष्ये वेदाहमङ्गपरमस्य हि योगमायां यूयं भवश्च भगवानथ दैत्यवर्यः
पत्नी मनोः स च मनुश्च तदात्मजाश्च प्राचीनबर्हिर्रिभुरङ्ग उत ध्रुवश्च इक्ष्वाकुरैलुमुचुकुन्दविदेहगाधि रघ्वम्बरीशसगरा गजनाहुषाद्याः मान्धात्रलरकशतधन्वनुरन्ति देवा देवव्रतो बलिरमूर्तिरयो दिलीपः सौभर्युतङ्कशिविदेवलपिप्पलाद सारस्वतोद्धवपराशरभूरिषेणाः यन्ये विभीषणहनूमदुपीन्द्रदत्त पार्थार्ष्टिषेण विदुरश्रुतदेववर्याः ते वै विदन्त्यतितरन्ति च देवमायाम् स्त्रीशूद्रहूढशवरा अपि पापजीवाः यद्यद्भुतक्रमपरायणशीलशिक्षास्तिर्यग्जना अपि किमुश्रुतधारणाये शश्वत्प्रशान्तमभयं प्रतिबोधमात्रं शुद्धं समं सदसतः परमात्मतत्त्वं शब्दो न यत्र पुरुकारकवान् क्रियार्थो मायापरीत्यभिमुखे च विलज्यमाना तद्वै पदं भगवतः परमस्य पुंसो ब्रह्मेति यद्विदुरजस्रसुखं विशोकं सद्ध्रियं नियम्य यतयो यमकर्तहेतिं जह्युस्वरा निपानखनित्रमिन्द्रः सश्रेयसामपि विभुर्भगवान् यतोऽस्य भावस्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातुविगमेन विशीर्यमाणे व्योमेव तत्र पुरुषो न विशीर्यते जः सोऽयन्ते विहितस्तात् भगवान् विश्वभावनः समासेन हरेर्नान्यदन्यस्मात् सदसच्चयत् इदं भागवतं नाम यन्मे भगवतोदितं सङ्ग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवती नृणां भक्तिर्भविष्यति सर्वात्मन्यखिलाधारेति संकल्प्य वर्णय मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः शृण्वतः श्रद्धया नित्यं माययात्मानमुह्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे ब्रह्मनारदसंवादे सप्तमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय